येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। व्रातेन जीवति इति सूत्रपर्यन्तं वयं ह्यः पठितवन्तः। व्रातेन जीवति तत्र व्रातेन जीवति इति 182 अग्रिमं सूत्रं साप्तपदीनं सख्यम् इति अग्रिमं सूत्रं। साप्तपदीनं सख्यम् तत्र सप्तपदी इति भवन्तः जानन्ति। विवाहसन्दर्भे सप्तपदी इति उच्यते। तद् अस्ति, तदेकसप्तपदी तत्र अस्ति एव। अत्र किञ्चित् भिन्नमस्ति। अत्र सख्यविषये वदति सप्तपदीनं सख्यं सौहृदं मैत्री इति तत्र अनुवृत्ति खञ्जप्रत्ययविधायकं सूत्रमेतत्। खञ्जप्रत्ययः भवति सप्तपदशब्दात् तृतीयान्तात् अवाप्यं सख्यम् इत्यर्थे खञि सप्तपदीनम् इति भवति इत्यर्थः। सूत्रे अस्ति सप्तशब्दात् तृतीयान्तात् अवाप्यं सख्यम् इत्यर्थे खञि सप्तपदीनं भवति इति। सप्तभिः पदैः इति पदविक्षेपैः इत्यर्थः। शब्द निष्पादनं क्रियते वस्तुतः सप्तपदीनम् इति। सप्तपदीनं सख्यम् इत्यर्थे तृतीयान्त सप्तपद शब्दात् मित्रता सख्यम् इत्यर्थे खञ् प्रत्ययान्त सप्तपदीनम् इति शब्दः निपात्यते। कारणम् अयं किमर्थम् इत्युक्ते शास्त्रीय संप्रदायानुसारं सप्तपदी इति क्रिया भवति विवाहसम्बन्धे। तत्रापि मित्रभावः अस्ति। एवमेव अत्रापि सप्तपदैः सप्तशब्दैः इत्यर्थः। पदानि इति शब्दाः। सप्तशब्दैः मित्रतां प्राप्नोति इत्यर्थः। अर्थात् किञ्चित् कालस्य सहवासेन वार्तालापेन सप्तशब्दानां वार्तालापेन मैत्रीम् अवाप्यते, मैत्रीं प्राप्नोति इत्यर्थे सप्तपदीनं सख्यं। तयोः सख्यं कीदृशं? तर्हि सप्तपदीनं सख्यम् इत्यत्र अत्यन्तः हल्का। इदानीं परिचितः अल्पकालेन मैत्री जाता इत्यर्थे सप्तपदीनं सख्यम् इत्युच्यते। दीर्घकालीनं नास्ति। सप्तपदीनं सख्यम् इत्युक्ते अल्पकालिकं, ह्रस्वकालिक मैत्री। इदानीमेव दृष्टम् अल्पकालस्य सहवासः सप्त अष्टशब्दानाम् उच्चारणं कृतं, तन्मध्ये मैत्री जाता इति। तर्हि तादृशमस्ति तत्र तदेकमस्ति। तदेव सप्तभिः पदैः इति उक्तं। सप्तभिः पदैः इत्युक्ते पदविक्षेपैः इति।
सप्तभिः पदैः अवाप्यम् इत्यर्थे सप्तभिः पदैः अवाप्यम् इत्यर्थे तत्र सप्तपदीनम् इति शब्दः निष्पन्नः। तावदेव। अग्रिमं सूत्रं हयङ्गवीनं संज्ञायाम् इति अग्रिमं सूत्रम्। हयङ्गवीनं संज्ञायाम् हयङ्गवीनं संज्ञायाम् निपातयति। अत्रापि निपातनमस्ति। ह्योदोहस्य गोदोहस्य हियङ्गुरादेशः विकारार्थे खञ् च निपात्यते इति उक्तम्। हयङ्गवीनम् इत्युक्ते वस्तुतः नवनीतं मखन्। हयङ्गवीनम् इत्यस्य कः अर्थः? नवनीतम् इत्यर्थः। रघुवंशे अस्ति हयङ्गवीनमादाय इति प्रथमसर्गे कालिदासेन प्रयुक्तः शब्दः हयङ्गवीनम्। हयङ्गवीनम् इत्युक्ते नूतनं नवनीतम् इति, पुरातनं न। इदमिदानीं ह्यः गोदोहः जातः, तस्य दुग्धस्य दधि अभवत् सायङ्कालपर्यन्तं अथवा प्रातःकालपर्यन्तं, तस्मात् निष्कासितं नवनीतम् इति विनूतनं नवनीतम् इति अर्थे हयङ्गवीन शब्दः। पुरातन नवनीतं भवति गृहे फ्रिड्ज् मध्ये, तद् हयङ्गवीनं नास्ति, तद् मक्खन् अस्ति। यद् ह्यः इदमिदानीं कृतम्, इदमिदानीं ह्यः गोदोहः जातः, तस्य दधि अभवत्, तस्मात् निष्कासितं नवनीतं चेत् हयङ्गवीनम् इति अस्ति। सोऽपि शब्दः निपात्यते अत्र। तत्र कथं? ह्यस् इति अव्ययं, ह्यः ह्यस् इति अव्ययं पूर्वेद्युः इत्यर्थः। ह्यः इति शब्दस्य कः अर्थः? पूर्वेद्युः इत्यत्र अर्थः। तत्र उत्पन्नः गोदोहः, अर्थात् ह्यः जातः गोदोहः। दोहः इति पयः इत्यर्थे लाक्षणिकम्। गोदोहनम् अर्थः नास्ति, गोदोहः इत्युक्ते गोपयः। ह्यः गोदोहः। तस्मात् षष्ट्यन्तात् विकारार्थे खञि ईनादेशे किं भवति? ह्योदोह इत्यस्य ह्योगोदोह इत्यस्य स्थाने हियङ्गु इति आदेशः निपात्यते। ह्योगोदोहः इत्यस्य स्थाने हियङ्गु इति आदेशः तत्र निपात्यते। तर्हि हियङ्गु इति प्रकृति इदानीं हियङ्गु अभवत्। ह्योगोदोह इति प्रकृति, तस्मात् विकारार्थे खञ्, ह्योगोदोह खञ्, प्रकृतेः स्थाने अनेन सूत्रेण हियङ्गु इति निपातः। तर्हि हियङ्गु खञ् खञ् ईन आदेशः। हियङ्गु इत्यस्य उकारस्य ओर्गुणः इति गुणः। हियङ्गो ईन आदिवृद्धि हि है भवति, हयङ्गवीन इति भवति। हयङ्गवीन इति हियङ्गु इति आदेशः निपातितः। दुह्यत इति दोहः क्षीरम् इत्यर्थः। दोहशब्दस्य क्षीरम् इत्यर्थः। तर्हि ह्योगोदोहः इत्युक्ते ह्यस्तनदुग्धम् इत्यर्थः। ह्योगोदोहः ह्योगोदोहस्य विकारः हयङ्गवीनम् नवनीतम् इत्यर्थः। ह्योगोदोहस्य विकारः
अयंगवीनम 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 इत्यर्थः। तावदेव अस्ति। ह्यः गोदोहस्य विकारः। ह्यः गोदोः तर्हि गोदोः शब्दस्य क्षीरम् इत्यर्थः। गोः क्षीरम् इत्यर्थः स्वीकरणीयः। गोः दुग्धम् इत्यर्थः स्वीकरणीयः। तर्हि तस्मात् निर्मितं तस्मात् कृतं तस्य विकारः अयंगवीनम् इत्यर्थः। अग्रिमं सूत्रम् तस्य पाकमूले पील्वादि कर्णादिभ्यः कुणब्जाहचौ इति। तत्र विशिष्टं विचित्रं प्रत्ययद्वयम्। एकः प्रत्ययः कुणप्, अपरः प्रत्ययः जाहच् इति प्रत्ययद्वयम्। कुणप् प्रत्ययः जाहच् प्रत्ययः। तस्य पाकमूले पील्वादि कर्णादिभ्यः गणद्वयम्। पील्वादिगणः कर्णादिगणः। पीलु कर्कन्धु शमी करीर बल बदर अश्वत्थ इति पील्वादिगणः। कर्ण अक्षी नख मुख केश पाद गुल्ब भ्रू शृंग दंत ओष्ठ पृष्ठ इति कर्णादिगणः। शरीरावयवाः सामान्यतः इति गणद्वयम्। पील्वादिगणः कर्णादिगणः यथासंख्यमनुदेशसमानम्। पील्वादिगणात् कुणप्रत्ययः। कर्णादिगणात् कर्णादिगणपठितशब्देभ्यः जाहच् प्रत्ययः। तत्र एवं प्रत्ययद्वयं तत्र भवति। तर्हि षष्ठी समर्थ पील्वादि तथा कर्णादि प्रातिपदिकेभ्यः तत्र पश्यतु। तस्य पाकमूले इति समाहारद्वन्द्वसप्तमी। पाकः परिणामः। पाकः इत्यस्य अत्र परिणामः इत्यर्थः। यदा फलानाम् इत्यादिकं परिणामः, न तु पाकः इति अस्माकं पाकः तथा न। तर्हि षष्ठ्यन्तेभ्यः पील्वादिभ्यः पाके अर्थे कुणप्। कर्णादिभ्यस्तु मूले अर्थे जाहच् इति सूत्रार्थः भवति। तत्र किमस्ति? षष्ठ्यन्तेभ्यः पील्वादिभ्यः पाके अर्थे कुणप्। पाकार्थे कुणप् प्रत्ययः भवति पील्वादिगणपठितशब्देभ्यः। कर्णादिगणपठितशब्देभ्यः तस्य मूलं। यदा कर्णमूलं, कर्णस्य मूलं, कर्णमूलं यद् मूले अर्थे जाहच् इति प्रत्ययः भवति। जाहच्। एवमस्ति। तर्हि प्रथमम् उदाहरणं पीलूनां पाकः पीलुकुणः। तत्र कुणप् इति प्रत्ययः पकारस्य लोपः भवति, कुण इति अवशिष्यते। पीलुकुण पीलुकुण पीलूनां पाकः। यदा तस्य पक्न पीलु इति तत्र कश्चन वृक्षविशेषः, तस्य फलं, तस्य परिणामः, तस्मिन् अर्थे पीलु शब्दात् कुणप्। पीलु शब्दात् कुणप् इति भवति। पीलु शब्दात् कुणप्। तर्हि पीलुकुणः इति शब्दः भवति। पीलुकुणः। तदनन्तरम् अग्रिमः शब्दः अस्ति जाहच्। जाहच् इति। जाहच् इति वस्तुतः चुदु इति सूत्रेण तस्य जकारस्य लोपः भवितुमर्हति, परन्तु तत्र विशिष्टप्रयोजनं किमपि नास्ति तस्य लोपं कृत्वा।
यदा स्वरविषयविधायक स्वरविधिः सामान्यतः स्वरनिमित्तं तद् भवति, परन्तु अत्र स्वरविधिः नास्ति एतेन। तेन कारणेन तत्र आचार्यः मनोरमाकारः सूचयति जाहचः तु जकारस्य प्रयोजनाभावात् न इत्संज्ञा। तत्र विशिष्टं किमपि इत्संज्ञकं कृत्वा कोऽपि लाभः नास्ति। तेन कारणेन तत्र इत्संज्ञा नास्ति चुडु इति सूत्रे। तर्हि जाहच् जाहचेव भवति, चकारस्य लोपः भवति अन्तिमं जाह इति भवति। तर्हि कर्णस्य मूलम् इत्यर्थे कर्णशब्दात् जाहच् प्रत्ययः भवति, चकारस्य संज्ञालोपः भवति, कर्णजाः इति प्रयोगः भवति। कर्णजाः इति कर्णमूलम् इत्यर्थः। कुत्रचित् प्रदेशे प्रयोगः स्यादेव इति वयं तथा चिन्तयामः। तावदेव अस्ति। तत्र जाहजस्तु जकारस्य प्रयोजनाभावात् न इत्संज्ञा इति उक्तम्। अस्मिन् प्रकरणे अग्रिमं सूत्रं पक्षातिः इति अग्रिमं सूत्रं। पक्षात् तिः इति पदच्छेदः। पक्षात् तिः, पक्षात् तिथि, पक्षशब्दात् षष्ट्यन्तात् मूले अर्थे ति प्रत्ययः स्यात्। तत्र मूल तस्य जडम् इत्यर्थः। पंखः भवति खलु, पक्षिणां पंखः भवति, सः पक्षः इत्युच्यते। पक्षी पक्षः। तर्हि तस्य पक्षस्य मूलम् इत्यर्थः। पक्षशब्दात् षष्ट्यन्तात् मूले अर्थे ति प्रत्ययः स्यात्। तर्हि पक्षस्य मूलम् इत्यर्थे पक्षति मूलग्रहणमात्रम् अनुवर्तते। पूर्वसूत्रे किमस्ति? तत्र तत्र मूले पील्वादिकर्णादिभ्यः इति अस्ति खलु, तस्मात् सूत्रात् मूलग्रहणम् अनुवर्तते। तस्य मूले पक्षशब्दः द्विधा प्रयुज्यते। एकः तु मासार्थः पक्षः, पाक्षिकम् इति वयं वदामः, मासार्थः। अपरः तु पक्षि अवयवः, पक्षिणः अवयवः। उभयत्रापि भवति। तयोर्मूले पक्षतिः इति अस्ति। तर्हि तत्र पक्षशब्देपि तस्य मूलं, तस्य आरम्भदिवसः वा यदा तथा अर्थः स्वीकरणीयः भवति। पक्ष इति मासार्धः इत्यर्थे। पक्ष्यवयवः इति तु स्पष्टं। पक्षस्य मूलं पक्षशब्दात् किं भवति? कः प्रत्ययः भवति? पक्षशब्दात् मूले अर्थे ति प्रत्ययः भवति। तर्हि पक्षति पक्षति इति शब्दः सुप्रत्ययरुक्ते विसर्गे पक्षतिः इति प्रयोगः। तेन वित्तश्चुञ्चुक्षणपौ इति अग्रिमं सूत्रं। प्रत्ययद्वयं। चुञ्चुप् इति प्रत्ययः, चणप् इति प्रत्ययः। प्रत्ययद्वयमस्ति अत्र। विचित्रप्रत्ययाः भवन्ति अग्रे। चुञ्चुप् इति एकः प्रत्ययः, चणप् इति अपरः प्रत्ययः। तत्र चुञ्चुप् चणप् तत्र पक्षद्वयम्। तस्य पूर्वं चुञ्चुप् इति प्रत्ययस्य पूर्वम् एक यकारः अपि अस्ति। तर्हि यचुञ्चुप्
यचणपौ इति वस्तुतः प्रत्ययौ तत्र यकारः प्रत्ययोः आदौ लुप्तनिर्दिष्टः इति महाभाष्यम्। महाभाष्यकारः तथा सूच्यते, यकारादि चुञ्चुप् चणपौ इति अस्ति। परन्तु एतद् तेन कारणेन तत्र चुञ्चुप् इति लोपः नास्ति। उभयत्रापि यकारपूर्वः अस्ति तत्, तेन कारणेन चकारः प्रथमः न, परन्तु यकारः आदौ एव लुप्तनिर्दिष्टः कृतः। तदपि तत्र नेट् समस्या केनापि प्रकारेण एकवारं ब्रेक् तु भवत्येव, अस्माकं भाग्ये तदेव अस्ति। तेन तर्हि यकारः प्रथमः, तस्य लोपं कृत्वा एव प्रयोगः कृतः। तर्हि यकारः प्रत्ययोः आदौ लुप्तनिर्दिष्टः, तेन चकारस्य न इत्संज्ञा, कारण चकारः पुनः प्रथमः नास्ति, तेन कारणेन प्रत्ययाद्यौ इति तद् न चलति। प्रत्ययाद्यौ चवर्ग टवर्गौ अस्ति खलु, अत्र प्रत्ययाद्यौ न चकारः, पूर्वं यकारः अस्ति, तस्य लोपः विजातः, लुप्तयकारः प्रयुक्तः इति एकः पक्षः। तत्र अपरः पक्षः अपि अस्ति। वस्तुतः चुटु इति सूत्रं षप्रत्ययस्य इति सूत्रद्वयं, तत्र उभयोरपि एतयोः विषये अनित्यता अस्ति इति एकः पक्षः अस्ति। किमर्थं तस्य तर्हि तत् कथं प्राप्नोति इति तस्य ज्ञापकमस्ति। आचार्यः चुटु इति भिन्नं सूत्रम् उक्तवान्, शप्रत्ययस्य इति भिन्नं सूत्रम् उक्तवान्। वस्तुतः एवमपि कर्तुं शक्यमासीत्। कथं? चुटुषाः प्रत्ययस्य इति एकसूत्रेण कार्यं भवति स्म। चु टु षाः प्रत्ययस्य इति एकसूत्रेण कार्यं भवति स्म। तर्हि सूत्रद्वयस्य का आवश्यकता? चुटु ष प्रत्ययस्य इति सूत्रद्वयस्य आवश्यकता का इति प्रश्नः। तर्हि तेन कारणेन किमस्ति, तत्र एवं सूत्रद्वयम् आचार्यः कृतवान्। चुटु इति भिन्नं, शप्रत्ययस्य इति भिन्नं, एकसूत्रं कर्तुं शक्यमासीत्। एकसूत्रं नाम चुटुषाः प्रत्ययस्य इति पर्याप्तं, चवर्ग टवर्ग ष। तथा आचार्यः न कृतवान् इति तत् ज्ञापकं। चुटु इति सूत्रम् अनित्यमस्ति, कुत्रचित् प्रवर्तते कुत्रचित् नास्ति इति काचित् एक व्याख्या कुत्र अस्ति? कुत्रचित् व्याख्या अस्ति चुटु इति। भाष्यकारः एतत् न अङ्गीकरोति, भाष्यकारस्य भिन्नं मतं। भाष्यकारः चकारस्य लोपः एतेन कारणेन न इति न, भाष्यकारमतं भिन्नं। तत्र भाष्यकारः वदति यकारप्रत्ययोः आदौ लुप्तनिर्दिष्टः इति पक्षद्वयं तत्र अस्ति। एनिवे, विषयः एकः, चकारस्य लुक्लोपः न भवति, इत्संज्ञालोपः नास्ति इति तस्य आशयः। तर्हि उभयदापि स्वीकर्तुं शक्यते। एकं तु चुडु इति सूत्रस्य अनित्यतां स्वीकृत्य, अन्यथा तु यदा वयं यकारपूर्वकम् इति कृत्वा, इति उभयदापि कर्तुं शक्यते। अस्तु, तर्हि वित्तः इति शब्दः अस्ति। तत्र विद्यया वित्तः, विद्याचुञ्चुः इति प्रयोगः। तत्र कथमस्ति? तृतीयान्त समर्थशब्दात् प्रतीतः ज्ञातः इति। वित्तः इत्युक्ते ज्ञातः, प्रतीतः इत्यर्थे चुञ्चुप् चणप् इति प्रत्ययद्वयं भवति। तृतीयान्ताद् वित्त इत्यर्थे चुञ्चुप् चणपो भवतः इत्यर्थः। वित्तः इति प्रसिद्धः इत्यर्थे प्रयुज्यते।
चकारस्य न इत्संज्ञा उपदेशे आदित्वाभावादित्यर्थः उपदेशे आदित्वं नास्ति तस्य अर्थात् यकारपूर्वकमस्ति यकारपूर्वकमस्ति इति कृत्वा तस्य किं नास्ति तस्य आदित्वं नास्ति इति कृत्वा आदित्वाभावात् तत्र किं नास्ति लुक् लोप इत्संज्ञालोपः न भवति तावदेव तस्मिन् विषये वक्तव्यमस्ति तर्हि विद्याचुञ्चुः इति उदाहरणं किमपि नास्ति विद्याशब्दः विद्यया वित्तः इत्यर्थे ज्ञातः इत्यर्थे विद्याकारणेन तस्य प्रसिद्धि पंडितः सः तेन कारणेन प्रसिद्धः इति विद्यया वित्तः इत्यर्थे कथं भवति विद्याशब्दात् चुञ्चुप् चुञ्चुप् प्रत्ययः पकारस्य संज्ञालोपः विद्याचुञ्चुः इति प्रयोगः कोऽपि पण्डितः अस्ति तमेव वक्तुं शक्यते एषः विद्याचुञ्चुपः अस्ति विद्याचुञ्चुः अस्ति पुनः विवरणं करणीयं भवति विद्याचुञ्चुः नाम किमिति अन्यथा जनाः चिन्तयन्ति एतस्य अपमाननं करोति इति विद्याचणः अपरः शब्दः विद्याचणः पश्यतु एते एतादृशाः शब्दाः सन्ति विद्याचणः चणप् प्रत्ययान्तः शब्दः चणप् विद्याचणः विद्याशब्दात् चणप् प्रत्यये पकारस्य संज्ञालोपे विद्याचणः इति शब्दः अग्रिमं सूत्रं विनञ्भ्यां नानाञौ न सः इति अग्रिमं सूत्रम् विनञ्भ्यां नानाञौ न सः विनञ्भ्यां नानाञौ न सः इति न सहेति संघातः संघातः न सहेति संघातः कथं संघातार्थे असह न सह इति न सह इति संघातः पृथक्त्वं सूचयति सह इत्युक्ते मिलित्वा इत्यर्थः न सह इत्युक्ते पृथक् इत्यर्थः तर्हि न सह इति पृथक्त्वं दर्शयति असहार्थे पृथक् भावे वर्तमानाभ्यां के शब्दाः वि तथा न एतेभ्यः न नान्य इति प्रत्ययद्वयं भवति असहार्थे इत्युक्ते पृथक् भावे वर्तमानाभ्यां केभ्यां वि इति प्रातिपदिकं न इति उपसर्गः अस्ति खलु उपसर्गाणामपि प्रातिपदिकत्वम् अस्ति तर्हि के शब्दाः प्रकृतिवाची वि तथा नञ् वि नञ् तेभ्यः ताभ्यां यथासङ्ख्यम् अनुदेशः समानं वि इत्यस्मात् न इत्यस्मात् नान्य इति प्रत्ययद्वयं भवति यथासङ्ख्यं न सः इति शब्दसङ्घातः तस्य अर्थः पृथक्त्वम् पृथग्भाव अर्थे वि तथा नञ् इति प्रातिपदिकाभ्यां किं भवति वि इत्यस्मात् न इति प्रत्ययः न इत्यस्मात् नञ् इति प्रत्ययः नान्य इति प्रत्ययः एवं प्रत्ययद्वयं विधीयते अत्र नानाञौ इति न इति प्रत्ययः नान्य इति प्रत्ययः वि इत्यस्मात् न इति प्रत्ययः नञ् इत्यस्मात् नान्य इति प्रत्ययः इति एवमेव रूप पश्यतु विना नाना इति शब्दः न सः इत्यर्थे वि
रहितम् इत्यर्थे वि वि शब्दात् वि इति उपसर्गः अस्ति तत्र वि तस्मात् न तर्हि विना इति भवति विना इति शब्दः भवति वि प्लस् न प्रत्ययः विना विना इति असहार्थं दर्शयति खलु विना इति असहार्थमेव दर्शयति पृथक्त्वं दर्शयति विना तेन विना जलेन विना इति पृथक्त्वं दर्शयति तर्हि तत्र किं भवति तत्र अव्ययभावः भवति अव्ययादाप्सुपः अव्ययादाप्सुपः इति सूत्रेण तत्र अव्ययसं लुक् लोपः भवति विनासु प्रथम एकवचनं सुप्रत्ययस्य अव्ययादाप्सुपः इति सूत्रेण किं भवति लुक् लोपः भवति लुक् लोपः भवति चेत् विना इति रूपं भवति एवमेवं नाना इति शब्दः नञ् पृथक् इत्यर्थे नञ् नकारः न प्लस् ना ञित् अस्ति प्रत्ययः ञित् अस्ति नञ् नान्य प्रत्ययः नित् अस्ति इति कृत्वा आदिवृद्धि तर्हि न ना भवति नाना इति शब्दः भवति समानार्थः विना नाना समानार्थः सुप्रत्ययः सुप्रत्ययस्य लुक् लोपे नाना इति शब्दः अस्तु तर्हि तत्र सूत्रार्थः स्पष्टः जातः असहार्थे पृथक् भावे वर्तमानाभ्यां विनञ्भ्यां स्वार्थे नानायौ प्रत्ययौ स्तः इति सूत्रार्थः विनञ् असहार्थे पृथक् भावे वर्तमानाभ्यां विनञ्भ्यां स्वार्थे नानायौ प्रत्ययौ स्तः इति सूत्रार्थः विस्तृतः सूत्रार्थः वेः शालच्छङ्कटचौ इति अग्रिमं सूत्रम् वेः शालच्छङ्कटचौ शालच्छङ्कटचौ इति अस्ति वेः शालच्छङ्कटचौ इति द्विपदं सूत्रं प्रत्ययद्वयं शालच् शङ्कटच् इति प्रत्ययद्वयं शालच् शङ्कटच् भवन्तः जानन्ति एते सर्वे शब्दाः विशालं विस्तृतम् इत्यर्थे विशालम् एतेषां शब्दानां निष्पत्तिः भवति वेः क्रियाविशिष्ट साधनवाचकात् स्वार्थे इति तत्र उक्तमस्ति क्रियाविशिष्टकारकवाचकात् स्वार्थे शालच् शङ्कटच् प्रत्ययौ स्तः इति यावत् इति सूत्रार्थः वि इति अस्ति न उपसर्गगत अर्थको तत्र क्रियाविशिष्टतां दर्शयति तत्र क्रियाविशेषत्वं दर्शयित्वा यदा क्रियाविशिष्ट साधनवाचकात् तत्र क्रियायाः विशेषणरूपेण भवति क्रियाविशिष्ट साधनवाचकात् वि इत्यस्मात् किं भवति क्रियाविशिष्ट कारकवाचक साधनवाचक इत्युक्ते कारकवाचक वि उपसर्ग प्रातिपदिक वि इति उपसर्ग रूप प्रातिपदिकमस्ति वि उपसर्ग प्रातिपदिकात् स्वार्थे शालच् अनन्तरं शङ्कटच् इति प्रत्ययद्वयं भवति
उपसर्गगत अर्थं स्वीकरोति। अत्र वि इत्यस्य प्रातिपदिकस्य उपसर्गगतम् अर्थं स्वीकृत्य तत्र अर्थवदधातुरप्रत्यय प्रातिपदिकमिति प्रत्ययः भवति। प्रातिपदिकसंज्ञा भवति, प्रत्ययः भवति। तत्र क्रियाविशिष्टत्वं कथं भवति? सर्वदा उपसर्गाणां क्रियाविशेषकत्वम् अस्ति। उपसर्गाणां स्वभावः कः? उपसर्गाः क्रियाविशेषकाः सर्वदा। तेन कारणेन क्रियाविशिष्ट इति, क्रियाविशिष्टशब्दः उपसर्गः, क्रियाविशिष्ट साधनवाचकः, अर्थात् तस्य क्रियाविशिष्टत्वमपि अस्ति उपसर्गत्वात्, अनन्तरम् अर्थवत्वम् अस्ति इति कृत्वा प्रातिपदिकसंज्ञा अपि अस्ति। तदेव साधनवाचकत्वम् इति। क्रियाविशिष्ट साधनवाचकात् स्वार्थे इति उक्तम्। पश्यतु, तत्र वि इति विस्तृतम् इत्यर्थे वि इत्यस्मात् शालच् प्रत्ययः भवति चेत् विशालम् इति रूपं भवति। चकारस्य लोपः, विशालच् चकारस्य संज्ञालोपः। विशालम् इति प्रयोगः भवति, शालच् प्रत्ययान्तः शब्दः। एवमेवं तस्मिन्नेव अर्थे वि इत्यस्मात् शङ्कटच् इति प्रत्ययः भवति चेत् विशङ्कटम् इति रूपं भवति। विशङ्कटम् इति रूपम्। विशङ्कटम् इत्युक्तेपि विस्तृतम् इत्येव अर्थः। विशङ्कटं नाम विस्तृतम् इति अर्थः। विशालं विशङ्कटम् इति शब्दद्वयं। कस्मिन् अर्थे? विस्तृतम् इत्यर्थे। एतादृशानां शब्दानां प्रयोगं कुर्वन्तु अग्रे। विशङ्कटं स्थानमस्ति अत्र इति वदतु। श्रुत्वा जनाः चिन्तयन्ति काचित् शङ्का अस्ति तत्र इति। विशङ्कटं स्थानं प्रयोगः नास्ति खलु। प्रयोगः नास्ति इति कृत्वा शब्दानां यदा काइन् वाल्यू इति वदति, करेन्सी वाल्यू, तद् न भवति। यदा प्रचलितः भवति, इदानीं 1000 रूप्यकाणां नोट् अस्ति, यदा भवतां गृहे 1000 रूप्यकाणां नोट् अस्ति चेत् तस्य वाल्यू नास्ति, कारणं तस्य विनियोगः नास्ति, न प्रचलति। एवमेवं शब्दानामपि यदि तस्य प्रचलनं नास्ति तर्हि तद् डेड् शब्दः इव भवति, मृतशब्दः भवति, तस्य प्रयोगः न भवति। तत् केवलं कर्गजे तिष्ठति, यदा तद् रूप्यकाणामिव। कटच् इति प्रत्ययविधायकं सूत्रं। सम्प्रोदश्च कटच्, सम्प्रोदश्च कटच्। सम्प्रोदश्च कटच्। सम्प्रोदः इत्युक्ते एवमेव उपसर्गाः। के उपसर्गाः? तत्र केचन उपसर्गाः भवन्ति। के उपसर्गाः भवन्ति? सम् प्र उत् इति सम्प्रोदः इति। सम्प्रोदः च कटच्। तत्र किमस्ति? सम् प्र उत् एभ्यश्च क्रियाविशिष्ट साधनवाचिभ्यः स्वार्थे कटच् प्रत्ययः स्यात्। चद् वेरपि वि इत्यस्यापि भवति। चकारग्रहणेन वि इत्यस्यापि ग्रहणं करणीयं पूर्वसूत्रात्। वि तर्हि सम् प्र उद वि एतेभ्यः कस्मिन् अर्थे? क्रियाविशिष्ट साधनवाचकात् स्वार्थे कः प्रत्ययः? कटच् प्रत्ययः स्यात् इत्यर्थः। कटच् प्रत्ययः। सङ्कटम् इति शब्दः, पश्यतु, सङ्कटम् इति शब्दः प्रसिद्धः। सङ्कटम् इति शब्दस्य कथं व्युत्पत्ति?
कटच् प्रत्ययान्तः शब्दः सः सम् इत्यस्मात् सम्प्रवृतश्च कटच् इति सूत्रेण कटच् प्रत्यये कट इति अवशिष्यते सङ्कटम् इति भवति रूपम् सम् कटच् परसवर्णः भवति सम् कटच् इति मकारस्य अनुस्वारः भवति अनुस्वारस्य इ परसवर्णः सङ्कटम् इति भवति प्रकटम् इति शब्दः भवन्तः वदन्ति खलु प्रकटदिवसः यदा गजानन महाराज प्रकटदिवसः इति उच्यते तर्हि प्रकटशब्दः कथं तस्मात् कटच् प्रत्ययः प्रकटम् इति शब्दः भवति उद्भूतम् इत्यर्थे उत्कटम् इति शब्दः उत्कट इच्छा इत्यादि प्रयोगाः भवन्ति उत्कटम् उद्भूतम् इत्यर्थे विकृतं विचित्र इत्यर्थे विकटम् इति शब्दः भवति वि इत्यस्मात् कटच् भवति चेत् विकटम् इति शब्दः भवति विकटम् इत्युक्ते विचित्रम् इत्यर्थः विकटम् इत्यर्थः अस्तु अहम् एवं पश्यामि इदानीम् एतत् किञ्चित् तादृश अष्टवार्तिकानि सन्ति अत्र एषः अष्टवार्तिकानाम् इदानीं भवान् रेकार्ड् बन्धु